ॐ स्कन्दमातृदेवतायै नमः ॐ मञ्जुभाषिण्यै नमः ॐ महाबलायै नमः ॐ महिमायै नमः ॐ मातृकायै नमः ॐ माङ्गल्यदायिन्यै नमः ॐ महेश्वर्यै नमः ॐ मानिन्यै नमः ॐ मुनिसंसेव्यायै नमः ॐ मृडान्यै नमः ॐ सर्वकालसुमङ्गल्यै नमः ॐ सर्वसुखप्रदाय नमः ॐ सर्वभोगप्रदायै नमः ॐ सौभाग्यदायै नमः ॐ षोडशाक्षरदेवतायै नमः ॐ शान्तरूपिण्यै नमः ॐ वागीश्वर्यै नमः ॐ विश्वरूपिण्यै नमः ॐ विश्ववासिन्यै नमः ॐ विश्वजनन्यै नमः ॐ वेदान्तलक्षणाय नमः ॐ चन्द्रवदनाय नमः ॐ चतुर्भुजायै नमः ॐ त्रिपुरायै नमः ॐ त्रिगुणाम्बिकायै नमः ॐ भगमालिन्यै UH नमः ॐ भद्रदायिन्यै नमः ॐ भगवत्यै नमः ॐ बालायै नमः ओम भूतधारिण्य नमः ओम मंजुभाषिण्य नमः ओम महाबलाय नमः ओम महिमाय नमः ओम लावण्यनिधिये नमः ओम भक्रक्षण नमः ओम ओं नमः ओम ओं नमः ओम ओं नमः ओम ओं नमः ॐ आग्नेयायै नमः ॐ विश्वगर्भायै नमः ॐ शतरुद्रहराय नमः ॐ स्वर्णगर्भायै नमः ॐ रुद्ररूपिण्यै नमः ॐ ध्यानगम्यायै नमः ॐ ज्ञानदायै नमः ॐ ज्ञानविग्रहायै नमः ॐ सर्वशत्रुविनाशिन्यै नमः ॐ निश्चलायै नमः ॐ भक्तरक्षणदीक्षायै नमः ॐ निरालम्बाय नमः ॐ करुणारससागरायै नमः ॐ सुराराध्यायै नमः ॐ आधिव्यादिप्रशमन्यै नमः ॐ पर्वतवर्धिन्यै नमः ॐ सर्वावगुणवर्जितायै नमः ॐ यज्ञमयायै नमः ॐ धनधान्यप्रवर्धिन्यै नमः ॐ यज्ञेशायै नमः ॐ तपोनिष्ठागरिष्ठायै नमः ॐ जगत्राणाय नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ आद्यन्तरहिताय नमः ॐ वाञ्छितार्थप्रदात्र्यै नमः ॐ कोटिसूर्यप्रभायै नमः ओम सर्वापन्निवारिण्ये नमः ओम वहिनिवासिन्ये नमः ओम सर्वसौभाग्यजनन्ये नमः ओम स्तोत्रप्रियाये नमः ओम ब्रह्मतेजो विवर्धिन्ये नमः ओम शिवान्ये नमः ओम ब्रह्मास्त्ररूपिन्ये नमः ओम सर्वदाये नमः ओम यज्ञप्रियाये नमः ॐ सर्वगायै नमः ॐ यज्ञमूर्त्यै नमः ॐ सर्वस्यै नमः ॐ शतमध्यायै नमः ॐ शण्यै नमः ॐ शतवरायै नमः ॐ साक्षिण्यै नमः ॐ सहस्रपरमायै नमः ॐ विद्युल्लताय नमः ॐ सर्वकारणायै नमः ॐ चिन्मयायै नमः ॐ सर्वरोगहारिण्यै नमः ॐ महाशक्त्यै नमः ॐ भयहारिण्यै नमः ॐ अर्धमात्राय नमः ॐ सर्वजनप्रियायै नमः ॐ जगन्मातृकायै नमः ॐ वरदहस्तायै नमः ॐ जगदाधारायै नमः ॐ सौभाग्यप्रदायिन्यै नमः ओ ओम नम ओं जयाय नम ओं सदाचारा नम ओं विजयाय नम ओं निर्विचारा नम ओं ओम नम ओं स्त्रोत्रििया नम ओं शिवशक् नम ओं अग्निमुख्य नम ओं सहस्रदलपदमस्थय नम ओं सूर्यकोटिशम्रभाय नम सर्वतन्त्रस्वरूपायै नमः ॐ सर्वमन्त्रात्मिकायै नमः ॐ स्कन्दमात्रे नमः